रुक्मिणीस्तव। लक्ष्मीं स्वयंवररुतामरिलग्नचित्तां सौन्दर्यसुन्दरकरीं करुणामृताब्धिं बिभ्रत्सुधाकरकरादिककान्तकान्तिं श्रीरुक्मिणीं स्वजनकल्पलतां नमामि। यत्पादपङ्कजरजकणपाविताङ्गा पापोऽपि शर्म लभते वृजनाद्विमुक्ता राजेश्वरीं कुटिलकुन्तलशोभितां तां श्रीरुक्मिणीं स्वजनकल्पलतां नमामि। यस्याः प्रसादमधुरक्षणदुष्टिपातो रङ्कं करोति धनदेन समं समृद्धं तां सर्वमङ्गलकरीं वरदां वरेण्यां श्रीरुक्मिणीं स्वजनकल्पलतां नमामि। पीताम्बरां कनकमौक्तिकदीप्तकाञ्चीं ताटङ्ककुण्डलपरिष्कृतकर्णपालीं काश्मीरजन्मतिलकाङ्कितभव्यबालां श्रीरुक्मिणीं स्वजनकल्पलतां नमामि। नारायणीं करसरोजधृताणुमध्यां वात्सल्यकुम्भलुलितोत्तमरत्नहारां सिञ्जत्सुवर्णमणिनूपुरमण्डिताङ्घ्रिं श्रीरुक्मिणीं स्वजनकल्पलतां नमामि। उत्फुल्लपद्मदलचारुविलोलनेत्रां सौभाग्यदाननिपुणां सुमुखीं प्रसन्नां देवादिदेवगणपूजितपादपद्मां श्रीरुक्मिणीं स्वजनकल्पलतां नमामि। यां शारदेति कवयो गिरिचेतिशैवा वेदान्तिनो परशिवां प्रकृतिं वदन्ति तां सर्वलोकजननीं परमां दयालुं श्रीरुक्मिणीं स्वजनकल्पलतां नमामि। श्रीपाण्डुरङ्गमहिषीं दुरितापहर्त्रीं सर्वार्थदां सुखमयीं सुमनोभिरामां भीमातटे नतजनोद्धरणाय दक्षां श्रीरुक्मिणीं स्वजनकल्पलतां नमामि। विदर्भनृपनन्दिनी कठिनविष्टप्रोपस्थितां मुकुन्ददयितां शुभां कनकभूषणालङ्कृतां स्वभक्तजनतारिणीं कलिमलौधविध्वंसिनीं अनन्तवरदायिनीम् अविरतं भजे रुक्मिणीम् अनन्तवरदायिनीम् अविरतं भजे रुक्मिणीम्।